वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशाला पक्षतः सर्वेषां सर्वासां च स्वागतं सुस्वागतं व्याहरामि। अहम प्रोफेसर किशोरचंद्र पाढ़ी। विषयः लघुशब्देन्दुशेखरः। इदं प्रथमं पत्रं पाठ्यांश नाम भुवादयो धातवः प्राग्रीश्वर निपाताः चादयो असत्वे। अद्य त्रीणि सूत्राणि आधृत्य व्याख्यानं प्रचलति। पाठ्यांशस्य मुख्यः अंशः क्रियावाचिनः प्रयोजनं भुवादिपदोपादानस्य फलं रीश्वरात् इत्यत्र पंचम्यर्थनिरूपणं निपातानां द्योतकत्वं वाचकत्वं वेति विचारः असत्त्वशब्दार्थः चादिगणस्य प्रयोजनम्। आदौ भुवादयो धातवः इति सूत्रम् आधारीकृत्य विचारः क्रियते। भवन्तः जानन्ति धातुशब्दः केवलं वैयाकरणसम्प्रदाये एव प्रचलितो न वर्तते, अपितु लोकेपि अत्यधिके महत्वपूर्णे व्यापकपरिवेशे धातुशब्दः प्रयुक्तो दृश्यते। व्याकरणे मूलभूते शब्दस्वरूपे प्रवृत्तिरूपे धातुशब्दः व्यवहृतः। लोके तु विभिन्नेषु खनिजपदार्थेषु प्रयुज्यते। व्याकरणे भाषाविज्ञाने च धातुः मूलभूतो वर्तते। सर्वं नाम धातुजमाह इति भाष्यवचनादपि एतदेव प्रतीयते। ऋक्प्रातिशाख्ये प्रत्ययविकरणादिरहिता प्रकृतिरेव धातुरिति कथ्यते। क्रियावचनधातुरिति प्राचीनाचार्यैः निगदितम्। दधाति धारयति क्रियारूपार्थमिति धातुः अथवा दधाति सर्वं नाम धातुजम् आह इति सिद्धान्तात् निष्पादनद्वारा प्रातिपदिकानि पुष्णाति इति धातुः। धातोः औणादिकः तुन् प्रत्ययः। अस्मिन् पाणिनि व्याकरणे संकेतकरणात् पारिभाषिकोऽयं धातुशब्दः। तथा च क्रियावाचकत्वेन सति भुवादिगणपठितत्वे सति पाणिनि संकेत संबंधेन धातुपदत्वम् एव धातुत्वम्। धातु संज्ञा विधानाय पाणिनिना सूत्रद्वयं प्रणीतं। तज्जथा भुवादयो धातवः सनाद्यन्ता धातवः इति। शुद्ध धातुः, धातु धातुः, नाम धातुः, मिश्र धातुः इत्यादि भेदेन धातु भेदाः व्याकरणशास्त्रे विविच्यन्ते। शुद्ध धातु निमित्तं भुवादयो धातवः इति सूत्रं पाणिनिना। एतदेव सूत्रं समाश्रित्य व्याख्यानं क्रियते। अधुना सूत्रार्थः उपस्थाप्यते। द्विपदमिदं सूत्रं भुवादयः इति प्रथमान्तं पदं, धातवः इति प्रथमान्तं पदं। भूश्च वाश्च इति विग्रहे द्वन्द्व समासे भुवौ इति रूपम्। आदिश्च इति एकशेषे आदि इति। भुवौ आदि येषाम् इति विग्रहे बहुव्रीहि समासे भुवादयः इति। भूशब्देन संबद्धः आदिशब्दः
व्यवस्थावाची अर्थात अवयववाची इति अर्थः। एवं च अत्र आदि शब्दः अन्यत्रापि संयुक्तः। भू शब्दः द्विविधः भवति, भूम्यर्थकः सत्तार्थकश्च। एवं वा शब्दोऽपि द्विविधः भवति, विकल्पार्थकः गत्यर्थकश्च। तत्र द्विविधस्यापि वा शब्दस्य लिंग संख्यान्वयर्थबोधकत्वात् असत्त्ववाचित्वम्। तत्साहचर्यात् भूशब्दो असत्तावाची सत्तार्थक गृह्यते, स च क्रियावाची। एवं च वा शब्दः गत्यर्थकः एव गृह्यते, तत्सादृश्यं च क्रियावाचकत्वेन इति ज्ञातव्यम्। अतएव क्रियावाचिनो भ्वादयो धातुसंज्ञाः स्युः इति सूत्रार्थः प्रदर्शितः लिखितेन सिद्धान्तकौमुद्याम्। तदनन्तरं क्रियावाचिनः प्रयोजनम् इति विषये विचारः क्रियते। सिद्धान्तकौमुद्यां वृत्तौ क्रियावाचिनः इति उक्तम्। तस्य किं फलम् इति जिज्ञासायां नागेशेन उक्तं यत् विकल्पार्थकस्य वा शब्दस्य निपातस्य धातुत्वे अप्रातिपदिकत्वात् सुप् अभावे पदत्वापत्तिः इति स्यात्। अस्य अयम् आशयो यत् विकल्पार्थकः वा शब्दो वर्तते अदादिगणेऽपि बाधातुः पठितः। विकल्पार्थकस्य वा शब्दस्य वा रूपत्व अविशेषात् गणपठित धातुरूपतया धातुसंज्ञा स्यात्। वा शब्दस्य धातुसंज्ञायां प्रातिपदिक संज्ञा न स्यात्। प्रातिपदिक संज्ञायाः अभावात् विभक्तिरुत्पत्तिरपि न भविष्यति। तथा च सुप्तिगन्तं पदमित्यनेन पदसंज्ञापि न स्यात्। एवं च वा करोति इत्यत्र तिङ्गः तिङ्गः इत्यनेन विधीयमानो निघातो न स्यात्। अनर्थकस्य निपातस्य प्रातिपदिक संज्ञा विहिता वर्तिककृता, तेन वा निपातस्य प्रातिपदिक संज्ञा स्यातिति नाशंकनीयं। भाष्ये तस्य वर्तिकस्य प्रत्याख्यानं कृतं। क्रियावाचिनः इति उक्तौ तु विकल्पार्थकस्य वा शब्दस्य धातुसंज्ञा न प्राप्नोति इति सिद्धान्तः। ततः क्रियात्व निरूप्यते। साध्यभूत व्यापारः क्रिया। साध्यत्वं च व्यापारे क्रियांतर अनाकांक्षत्वं। यथा क्रियया क्रिया विषयिणी आकांक्षा न भवति, सा साध्य क्रिया। क्रियावाचकः धातुरेव। एवं यत्र क्रियायां कारकान्वयः तादृश क्रियावाचिनः एव भ्वादयो धातुसंज्ञकाः भवन्ति। वा इत्यस्य वैकल्पिक क्रियाबोधकत्वेपि तस्य धातुत्वं नास्ति। तत्र कारकाणाम् अन्वयो न भवति, साध्य क्रियावाचकत्वाभावात्। एवं च साध्य क्रियायाः एव अत्र ग्रहणं भवति। अतएव भर्तृहरिणापि उक्तं यत् क्रियाभेदाय कालस्तु संख्या सर्वस्य भेदिका इति। अनेन भूत भविष्यत् कालावच्छिन्नत्वं क्रियात्वम् उपपन्नम्। तथा च
विकल्पार्थक वा शब्दस्य कालान्वयित्वाभावेन क्रियावाचकत्वं नास्ति। अस्धातोरपि भूत भविष्यत् काल संबंधात् क्रियात्वम् अस्ति इति सिद्धान्तः। भुआदि गण उपात्तस्य प्रयोजन विषये विचारः क्रियते। आणवयति, बटयति इत्यादि प्रयोगाणाम् असाधुत्वबोधनमेव भुआदिपद उपादानस्य प्रयोजनम्। आणवयति इत्यस्य आज्ञापयति इत्यर्थः, बटयति इत्यस्य वर्तयति इति अर्थः। यदि भुआदयः इति नोच्यते तदा आणवयति, बट्टयति इत्यादीनां क्रियावाचित्वेन धातुसंज्ञा प्राप्नोति। अतः तेषां साधुत्वापत्तिः स्यात्। धातुभागस्य साधुत्वे सर्वं साधु स्यात्। भुआदिग्रहणे कृते तु येषां प्रयोगाणां भुआदिगणे पाठाभावात् धातुसंज्ञा न स्यात्। एवं च एतेषां साधुत्वं नास्ति इति भुवादिसूत्रभाष्येऽपि उक्तम्। मनोरमायां तु हिरुक् पृथक् इत्यादीनाम् अवयवानां धातुसंज्ञावारणाय भुआदयः इति उक्तम्। हिरुगादीनां क्रियासमानाधिकरणत्वात् लिंगादि अनन्वयित्वाच्च क्रियावाचकत्वम् अस्ति। एतेषाम् अव्ययेषु पाठः अकजर्थः। अव्यय सर्वनाम्नाम् अकच प्राक्तेः इति अकच विधानार्थम् अव्ययेषु पाठः कर्तव्यः। अव्यये पाठ सामर्थ्यात् धातु संज्ञा न स्यात् इति वक्तुं न शक्यते। वस्तुतः येषां क्रियाकाङ्क्षा दर्शनेन क्रियावाचकत्वं नास्ति। स्तन्भुआदीनां धातु संज्ञा न प्राप्नोति इति शंका आयाति। स्तन्भुआदीनां धातूनां भुआदिगणे निर्देशो नास्ति। केवलं ऋतेर्यङ् इति सूत्रे ऋति इत्यस्य निर्देशः जृन् स्तन्भु स्तुन्भु इत्यत्र स्तन्भु पठितः। तत्र तु धातुत्वं प्रयुक्तं कार्यं दृश्यते, परन्तु भुआदिगणे एतेषां पाठाभावात् धातु संज्ञा न प्राप्नोति इति शंका जायते। अस्याः शंकायाः समाधानं नागेशेन विहितम्। येषां धातूनां भुआदिगणात् आरभ्य चुराद्यन्तं यावत् मध्ये पाठो नास्ति, तेषु उदित्वादि प्रयुक्तं शास्त्रीयं कार्यं धातु संज्ञां विना न निर्वहति। परन्तु स्तनुभुआदिषु धातु प्रयुक्तं कार्यं अंगादि विधानं दृश्यते। तत्सामर्थ्यात् अनुमीयते यत् स्तनुभु ऋति प्रभृतीनां धातूनां पाठः धातुगणे पूर्वम् आसीत्, अधुना केनचित् कारणेन लुप्तो यातः। इत्थं सूत्रपठितानां धातु संज्ञा स्वीकरणीया। इत्थं भुवादयो धातवः इति सूत्रं व्याख्यातम्। अस्य सूत्रस्य सारः उपस्थाप्यते।
भूवादयो धातवः इति धातु संज्ञा विधायकं सूत्रम्। भूश्च वाश्च इति भुवौ, आदिश्च आदिश्च इति आदि। अत्र एकशेषः भुवौ आदि येषाम् इति भुवादयः। अत्र बहुव्रीहि समासः। एकः आदि शब्दः व्यवहारवाची, अपरः आदि शब्दः प्रकारवाची अर्थात सदृशार्थकः। भू प्रभृतयः वा सदृशः इत्यर्थकः। क्रियावाचिनः भुवादयः धातु संज्ञा स्युः इति अर्थः। विकल्पार्थकस्य वा शब्दस्य धातु संज्ञा वारणाय क्रियावाचिनः इति उक्तम्। साध्यभूत व्यापारः क्रिया क्रियावाचकः धातुरेव। विकल्पार्थकस्य वा शब्दस्य कालानयित्वाभावात् क्रियावाचकत्वं नास्ति। आणवयति वटयति इत्यादि प्रयोगानां साधुत्ववारणाय भ्वादयः इति उक्तम्। भ्वादिगणे पाठ अभावोपि सूत्रपठितानां धातूनामपि धातु संज्ञा स्यात्। अधुना द्वितीयं सूत्रं यत् वर्तते प्राग्रीश्वरात् निपातः इति, तस्य सूत्रस्य व्याख्यानम् उपस्थाप्यते। अत्र विचार्य विषयाः भवन्ति। उपक्रमः, सूत्रार्थः, सूत्रे प्रग्रहणस्य प्रयोजनम्, अत्रार्थे भाष्ये प्रमाणम्, ईश्वरात् इत्यत्र पंचम्यर्थ प्रमाणम्, निरर्थक ईश्वर शब्दानुकरणं व्यर्थम् इति शंका, अत्र समाधानम्, निपातानां द्योतकत्वं वाचकत्वं वेति विचारः, पाठ्यांश संग्रह। आदौ उपक्रमः प्रस्तूयते। नामाख्यात उपसर्ग निपाताश्च इति चतुर्विधानि पदानि स्वीकृतानि प्रातिशाख्ये निरुक्ते महाभाष्ये च उच्चावचेषु अर्थेषु निपतन्ते इति निपाताः इति व्युत्पत्तिः प्रदर्शिता निरुक्तकारैः। उच्चावचेषु अनेक प्रकारेषु प्रतिपाद्येषु अर्थेषु प्रतिपादकत्वेन निपतन्ते वर्तन्ते इत्यर्थः। पाणिनिना निपात संज्ञा निमित्तं प्रग्रीश्वर निपातः इति अधिकार सूत्रं निर्माय 41 सूत्राणि प्रणीतानि। प्रथम अध्यायस्य चतुर्थ पादस्य पंचम सूत्रतः प्रथम अध्यायस्य चतुर्थ पादस्य अंतिमम् अथवा 97 सूत्र पर्यन्तं सूत्राणि प्रणीतानि। गति संज्ञा विशिष्टाः निपाताः, कर्म प्रवचनीय संज्ञा विशिष्टाः निपाताश्च इति भावेन चतुर्विधा भवन्ति। पाणिनीय निपात संज्ञा गति उपसर्ग कर्म प्रवचनीय संज्ञाभिः सह समन्विता भवति। अतएव प्राग्रीश्वर निपाताः इति अधिकारस्य प्रग्रहणं सार्थकं भवति। निपातः द्विविधो भवति, अव्युत्पन्नः व्युत्पन्नश्च। चादि प्रादिः अव्युत्पन्नः अर्थात चादिगणे पठिताः ये शब्दाः, प्रादिगणे पठिताः ये शब्दाः ते अव्युत्पन्नाः निपाताः भवन्ति। शुक्ल इत्यादि चुई प्रत्ययान्तः
पटपटा इति अच प्रत्यांतः निपातः व्युत्पन्नः। एवं प्रकारेण द्विविधः निपातः पाणिनि व्याकरणे दृश्यते। अधुना सूत्रार्थः उपस्थाप्यते। अत्र सूत्रे पदत्रयम् अस्ति। प्रागिति अव्ययं पदं, रीश्वरातिथि पंचम्यन्तं पदं, निपाताः इति प्रथमान्तं पदम्। अधिरीश्वरे इति सूत्रे रीश्वर शब्दः वर्तते। रीश्वर शब्दात् प्राक् निपाताः इत्यस्य अधिकारः वर्तते। अस्मात् सूत्रात् आरभ्य अधिरीश्वरे इति सूत्रात् प्राक् ये शब्दाः ते निपात संज्ञकाः भवन्ति। अत्र 41 सूत्रेषु निपातस्य अधिकारः वर्तते। निपातः एका संज्ञा भवति। अत्र सूत्रे निपात संज्ञा प्राक् ईश्वरात् संज्ञी इति। अधुना सूत्रे प्राग्ग्रहणस्य प्रयोजनं विविच्यते। रीश्वरातिथि पंचमी अनुपपत्त्या प्राकिति अध्याहारेण सिद्धे पुनः प्राग्ग्रहणम् अधिकारार्थं भवति। प्राङ् निपाताः इति पदद्वयम् अत्र अधिक्रियते। तेन प्राङ् निपाताः सन्तः उपसर्गसंज्ञकाः गतिसंज्ञकाः इति एवं अर्थेन निपात संज्ञायाः उपजीव्यतया उत्तरोत्तर संज्ञया न बाधः, किन्तु तत्र समावेशः एव। प्राग्ग्रहणाभावे निपाताः इति अधिकारे तु आकडारादिक संज्ञा इति नियमेन पर्यायतः एकैव संज्ञा स्यात्। उभयोः समावेशः च न भवेत्। इष्यते च गति उपसर्ग कर्म प्रवचनीयानामपि निपातत्वेन सामान्यतो बोधः। अतः सूत्रे प्राग्ग्रहणं क्रियते। प्राग्ग्रहण विषये भाष्य प्रमाणम् अधुना उपस्थाप्यते। उक्तं च भाष्ये अथ प्राग्वचनं किमर्थम् इति। प्राग्वचनं संज्ञा अनिवृत्त्यर्थं प्राग्ग्रहणं क्रियते। निपात संज्ञया अनुवृत्तिः यथा स्यात् अक्रियमाणे हि प्राग्वचने अनवकाशा गति उपसर्ग कर्म प्रवचनीय संज्ञा निपात संज्ञां बाधेरन्। क्रियमाणे हि प्राग्वचने सत्यां समास संज्ञायाम् एताः अव्यय संज्ञाः आरभ्यन्ते। तत्र वचनात् समावेशो भवतीति भाष्य वचनात् गति उपसर्ग कर्म प्रवचनीय संज्ञाः निपात संज्ञायाः अवयवरूपाः सन्ति इति प्रतीयते। रीश्वरात् इत्यत्र पंचम्यर्थः निरूप्यते। अधुना अधिरीश्वरे इति सूत्रात् परस्मिन् विभाषा कृञ् इत्यत्रापि निपात पद संबंधार्थम कारक विभक्तित्वात् रीश्वरात् इति ल्यवलोपे पंचमी। रीश्वर पद घटित सूत्रम अभिव्याप्य इति अर्थः। अत्र सूत्रे
ऋस्वरातित्यत्र या पंचमी सातु ल्यवलोपे इति उक्तम। तेन विभाषा कृ इत्यत्रापि अधीरीश्वरे इति अनुवृत्त्या ऋश्वर पद घटितत्वात् निपात संज्ञा सिद्ध्यति। यदि ल्यवलोपे पंचमीत्यर्थः न स्वीक्रियेत तर्हि अभिव्याप्य इत्यर्थः न स्यात्। तथा च अधीरीश्वरे इति सूत्रात् प्राक् इति अर्थे अधिशब्दस्य कर्म प्रवचनीयस्य निपात संज्ञा न स्यात्। संज्ञाभिः समावेशोऽपि न स्यात्। अतः अभिव्याप्य इत्यर्थः स्वीक्रियते। अधीरीश्वरे इति अभिव्याप्य प्राङ्निपाता इति अधिकारः। तेन प्राक् निपात संज्ञकाः सन्तः गत्यादि संज्ञकाः भवन्ति। ऋश्वर पदस्य अर्थवत्वाभावात् प्रातिपदिक संज्ञा न सिद्ध्यति। अतः प्रातिपदिकत्वाभावात् पंचमी न स्यात् इति मनसि शंका उदेति। वस्तुतः ऋश्वरे इत्यत्र भेदानुकरणत्वेन स्वरूपार्थकत्वेन अर्थवत्वमस्त्येव। अतः पंचमी उपपद्यते, नास्ति तत्र कोऽपि संदेहः। तदनन्तरं निरर्थक ईश्वर शब्दानुकरणं व्यर्थम् इति शंका। अधीरीश्वरे सूत्रे अधीः ईश्वरे इति पदच्छेदो भवति। अतः प्राक् ईश्वरात् प्रागीश्वरात् इति वक्तव्यं स्यात्। यतः ईश्वर शब्दः सार्थको भवति। ईश्वर शब्दस्तु निरर्थकः। निरर्थक शब्दस्य अनुकरणं किमर्थम् इति शंका आयाति। अत्र समाधानं क्रियते। रेफ सहितात् ईश्वरात् इति उक्ते ईश्वरे तोसुन्कशूनौ इति एतत् पर्यन्तम् अधिकारः स्यात्। प्रथमातिक्रमणे मानाभावात् एतन्न समीचीनम् इति शंका न करणीया। प्रत्यासत्ति न्यायस्यापि कुत्रचित् व्यभिचारो दृश्यते। अतः लौकिकं चातिवर्तते इति भाष्ये उक्तम्। द्वितीयं च वनान्तम् उदकान्तं च अनुव्रजन्ति इति तस्मात् रेफाधिकस्य अवधित्वं पाणिनिना कृतम्। ततः निपातानां द्योतकत्वं वाचकत्वं वा इति विचारः उपस्थाप्यते। नियमेन निपातयन्ति स्वार्थम् अन्यस्मिन् इति निपाताः इति अन्वर्थसंज्ञया येषां द्योतकत्वमेव इति केचन प्रतिपादयन्ति। निपात इति महत्याः संज्ञायाः करणं प्राचाम् अनुरोधेन। किन्तु अत्र विषये नागेशस्य सम्मतिः नास्ति। अतः अन्वर्थसंज्ञया द्योतकत्वम् एव न स्वीकरणीयम्। किन्तु यथा प्रयोगं यथा कार्यं निपातानां द्योतकत्वं वाचकत्वं च बोध्यम् इति नागेशेन समाहितम्। निपात विषये पक्षत्रयं दृश्यते। निपातानां द्योतकत्वे वाचकत्वं सहकारित्वम्। अर्थात् धातु उपसर्गाभ्याम् एव अर्थबोध जायते, न केवलेन धातुना नापि केवलेन उपसर्गेण। उपसर्गस्तु शक्तिमात्रं करोति इति हेतोः
उपसर्गाः सहकारिणो भवन्ति। प्रादीनां चादीनां च निपातानां द्योतकत्वम् इति वैयाकरणानां मतम्। प्रादयो द्योतकाः चादयो वाचका इति नैयायिकानां मतम्। वस्तुतः नैयायिकमतं न युक्तं प्रादीनां वाचकत्वे भूयान् प्रकर्षः कीदृशो निश्चयः इतिवत् भूयान् प्रः कीदृशो निः इत्यपि स्यात्। एवं च शोभन समुच्चयः द्रष्टव्यः इति यथा प्रयोगः भवति तथा शोभनं च द्रष्टव्यः इत्यस्यापि आपत्ति। अर्थात समुच्चय इति पदस्य स्थाने च इति प्रयोगः कर्तव्यः। प्रकर्षः इति पदस्य स्थाने प्र इति प्रयोक्तव्यः। निश्चयः इत्यस्य स्थाने निः इति वक्तव्यः। किंच निपातानां वाचकत्वे काव्यादौ अन्वयो न स्यात्। रघुवंशे एकः श्लोकः वर्तते। शरैरुस्त्रैरिव उदीच्यान् उधरिष्यन् रसानिव इत्यत्र उष्र सदृशैः शरैः रस सदृशान् उदीच्यान् उधरिष्यन् इत्यर्थः। अयञ्च उष्रादि शब्दानां तत्सदृश परत्वे इव शब्दस्य द्योतकत्वे सत्येव संगच्छते। किंच निपातानां वाचकत्वे साक्षात् क्रियते गुरुः इत्यादौ कर्मणि लकारो न सिद्ध्येत। सकर्मक धातोरेव कर्मणि लकारो विधीयते। अत्र तु साक्षात्कारार्थे कृ धातुः न सकर्मकः। एवं अस्य सूत्रस्य व्याख्यानं समाप्तम्। अधुना विषयस्य सारः उपस्थाप्यते। प्रागरीश्वर निपाताः इति निपात संज्ञा विधायकं सूत्रम्। सूत्रमिदम् अधिरीश्वरात् इति सूत्रपर्यन्तम् अधिकारत्वेन उपतिष्ठते। ऋश्वरात् इत्यत्र ल्यब्लोपे पंचमी अभिव्याप्य इत्यर्थः। एकचत्वारिंशत् सूत्रेषु निपातस्य अधिकारो वर्तते। अधुना अत्र निपातः संज्ञा प्राक्रीश्वरात् संज्ञे गत्युपसर्ग कर्म प्रवचनीयानामपि निपातत्वेन सामान्यतो बोधः भवति। प्राङ्निपाताः सन्तः उपसर्ग संज्ञाः गति संज्ञाश्च विधीयन्ते। अत्र आकड़रादेका संज्ञा इति नियमेन उत्तरोत्तर संज्ञया बाधो न भवति किंतु समावेशः एव। ईश्वरे तुशुनकशुनौ इति एतत् पर्यन्तम् अधिकारः यथा न स्यात् तदर्थं रेफसहितस्य ईश्वर शब्दस्य पाठः कृतः। वैयाकरणानां मते निपाताः द्योतकाः भवन्ति। अधुना यत् तृतीयं सूत्रं वर्तते चादयो अशत्वे इति तस्य सूत्रस्य व्याख्यानम् उपस्थाप्यते। अत्र विचार्य विषयाः भवन्ति। उपक्रमः, सूत्रार्थः, असत्वशब्दार्थः, असत्व इत्यत्र पर्युयासः, पर्युयासपक्षे विप्रशब्दघटक प्रशब्दस्य निपात संज्ञा इति शंका, प्रसज्य प्रतिषेधपक्षे न दोषः। अत्र समाधानं सूत्रे चादिग्रहणस्य प्रयोजनं पाठ्यांश संग्रह। आदौ उपक्रमः उपस्थाप्यते। निरुक्त शास्त्रे उपसर्गः निपातः इति भेदद्वयं सर्वप्रथमतया परिकल्पितम्। अतः परवर्तिनः आचार्याः निपातानां विचार प्रसंगे तादृशं भेदद्वयं विचारितवन्तः। चादय उपमार्थकाः, कर्मोपसंग्रहार्थकाः, पादपूरणाः इत्यादयः निपातभेदाः शास्त्रे दृश्यन्ते। पाणिनि व्याकरणेषु
शुद्ध निपातः गतिः कर्म प्रवचनीयः इत्यादि भेदेन विभागः प्रदर्शितः पाणिनिना। गणपाठे पठिताः निपाताः शुद्ध निपाताः सिंपल पार्टिकल भवन्ति। एतादृश निपातः द्विविधः यथा चादिः प्रादिः। चादिगणे पठिताः शब्दाः चादि निपातः। व्याकरणशास्त्रे च चादिगणं पुरस्कृत्य निपातनं लक्षितं। तथा च चादयो षत्वे इति पाणिनि सूत्रं वर्तते। अधुना सूत्रार्थः उपस्थाप्यते। द्विपदमिदं सूत्रं चादयः प्रथमान्तं असत्वे सप्तम्यन्तं च आदिः येषां ते चादयः। अत्र बहुव्रीहिसमासः। यद्यपि अत्र अन्य पदार्थश्च प्रथम अवयवक समूह विवक्षितः तथा च आदिः यस्य इति वक्तुं युक्तं। तथापि उद्भूत अवयव समूहस्य विवक्षितत्वेन बहुवचन प्रयोगः कृतः। एवं चादयो असत्वे इत्यत्र यत् असत्वपदं वर्तते तत्र सत्वं नाम द्रव्यं न द्रव्यम् अद्रव्यं तस्मिन् अद्रव्ये प्राक्रीश्वरात् निपातः इति सूत्रात् निपातः इति अधिक्रियते। चादयः उद्देश्यवाचकं पदं निपाताः विधेयवाचकं पदं निपात संज्ञा विधायकं सूत्रम् इदं। तथा च असत्वे चादयः संज्ञे निपाताः संज्ञा। अद्रव्यार्थाः चादयो निपात संज्ञाः स्युः इति सूत्रार्थः। अधुना असत्व शब्दार्थः निरूप्यते। सीदन्ति निविशन्ते विशेषण भावेन जाति गुण क्रिया यत्र इति विग्रहे अधिकरणे शदेः औणादिकस्त्व प्रत्ययः द्रव्ये एव विशेषणतया जात्यादयः निविशन्ते इति सत्वं द्रव्यम्। नैयायिकोक्तं खित्यादिरूपं द्रव्यं नात्र विवक्षितं किन्तु सर्वनाम परामर्श योग्यं द्रव्यं यो हि अर्थः यत्तदादि सर्वनाम्ना बोध्यते तदेव द्रव्यं। तथा च घटो अस्ति अत्र घटो द्रव्यं। घटत्वम् अस्ति इत्यत्र घटत्वं द्रव्यं। पाचकः इत्यत्र क्रियाश्रयो द्रव्यं। शुक्लो गुणोपि द्रव्यं। तदुक्तं वाक्यपदीये वस्तु उपलक्षणं यत्र सर्वनाम प्रयुज्यते द्रव्यम् इत्युच्यते सो अर्थः भेद्यत्वेन विवक्षितः इति। अर्थात भेद्यत्वेन विशेष्यत्वेन सिद्धरूपो यो अर्थः स्वार्थेन विशेष्यतया विवक्षितः तद द्रव्यम् इति अर्थः। लिंग संख्यान्वयी द्रव्यम् इत्यपि लक्षणं वर्तते। एवं पशु शब्दः चादिगणे पठितः किन्तु पशुः छागः इत्यत्र लिंग संख्याकारकान्वितः स्यात् तदा च निपात संज्ञको न भवति। अन्यत्र पृष्ठं पशुमन्यते इति वाक्ये पशु शब्दः सम्यक् अर्थे निपात संज्ञको अस्ति। इत्थम् अद्रव्यत्वे सति चादिगण पठितत्वं निपातत्वम् इति सिद्ध्यति। अश्वत्वे इत्यत्र पर्युदासः इति निरूप्यते। न सत्वे असत्वेति नय तत्पुरुष समासः। असत्व पदघटको नय पर्युदासो भवति लाघवात्।
प्रसज्य प्रतिषेध स्वीकारे वाक्यभेद असमर्थ समास कल्पना क्रियाध्याहारः इति गौरवं स्यात्। अत्र प्रसज्य प्रतिषेध पक्षः गौरवग्रस्तत्वात् न समीचीनः। पर्युदास पक्षे सत्वभिन्ने अर्थे चादयो निपाताः इति एकमेव वाक्यं भवति। प्रसज्य प्रतिषेध पक्षे चादयः निपात संज्ञाः भवन्ति। सत्ववाचिनः निपात संज्ञाः न इति वाक्यद्वयं स्यात्। एवं च भवति क्रियायाः अध्याहारः कर्तव्यः तथा नयः भवति क्रियया स अन्वयेन सत्वशब्देन असंभदात् असमर्थ समासस्य कल्पने गौरवं स्यात्। अतः प्रसज्य प्रतिषेध अपेक्षया पर्युदास स्वीकारः एव युक्तः। पर्युदास पक्षे विप्रशब्द घटक प्रशब्दस्य निपात संज्ञा स्यातिति शंका आयाति। विशेषणे जनानां मनोरथान् प्राति पूरयति इति विग्रहे विपूर्वकः प्राधातोः कप्रत्यये आकारलोपे च विप्रशब्दः निष्पन्नः। विशब्दस्य द्योतकत्वात् पूर्णकर्तृरूपार्थः वाचकः प्रशब्दः। पूर्णरूपा क्रिया द्रव्यं न भवति। प्रशब्दः पूर्णरूपस्य अद्रव्यस्य प्रतिपादकः। अतः प्रशब्दः असत्ववाची अथवा पूर्णविशिष्टकर्ता इति समुदायस्य द्रव्यत्वाभावात् तादृशः समुदायवाची प्रशब्दः असत्ववाची। अतः प्रशब्दस्य निपात संज्ञा प्राप्नोति इति शंका। एवं च प्रसज्य प्रतिषेध पक्षे अयं दोषः न भवति। प्रसज्य प्रतिषेध पक्षे द्रव्यार्थक निपात संज्ञायाः विधानात् न दोषः। अर्थात् द्रव्यवाचिनः निपात संज्ञा न भवति इत्यर्थः। विप्रशब्द घटकः प्रशब्दः कर्तृवाचकः तथा च प्रशब्दः द्रव्यवाची अतः निपात संज्ञा न प्राप्नोति। अत्र समाधानम् उपस्थाप्यते। वस्तुतस्तु प्रसज्य प्रतिषेधो न युक्तः गौरवात्। एवं च विशिष्यतया द्रव्य भिन्नार्थ वाचिन चादयोः निपाताः इति अर्थ स्वीकारे पर्युदास पक्षेपि विप्रशब्दे न दोषः। प्रशब्दस्य तु विशेष्य तद्द्रव्यवाचित्वमेव। अत्र प्रशब्दः कर्तृवाचकत्वेन द्रव्यवृत्तिविशेष्यताक उपस्थितिजनकः एव। लिंग संख्याकारकान्वयी द्रव्यम् उच्यते। अत्र प्रशब्दः विशेष्यतया लिंग संख्यान्वयिनं पुरुषं सूचयति। अतः प्रशब्दे निपात संज्ञा न प्राप्नोति। इत्थम् अस्य समाधानं नागेशेन विहितम्। एवं अत्र सूत्रे चादिग्रहणस्य प्रयोजनं विविच्यते। सूत्रे चादिपद उपादानाभावे अद्रव्यार्थकानां स्वरादिगण पठितानामपि निपात संज्ञा स्यात्। तेन प्रातर इत्यत्र स्वरादि पठितस्य निपातत्वेन निपाताः आद्युदात्ताः इति सूत्रेण आद्युदातत्वं स्यात्। तद्वारणाय सूत्रे चादिग्रहणं कृतम्। इत्थम् इदं सूत्रं व्याख्यातम्। अधुना अस्य सूत्रस्य सारः उपस्थाप्यते।
चादयो अश्वत्वे इति निपात संज्ञा विधायकम सूत्रम च आदिः येषां ते चादयः बहुव्रीहि समास। प्राग्रीश्वर निपातः इति सूत्रात् निपात पदम अनुवर्तते। अत्र अशत्वे चादयः संज्ञे निपाताः संज्ञा। शीदन्ति निविशन्ते विशेषण भावेन जाति गुण गुण क्रिया यत्र इति सत्वम। अधिकरणे सद्धातुः औणादिकः त्वप्रत्ययः। सत्वम नाम द्रव्यम लिंग संख्या कारकान्वयित्वम द्रव्यम। असत्वे इत्यत्र पर्युदासः लाघवात्। प्रसज्य प्रतिषेध स्वीकारे वाक्य भेदः क्रियाध्याहारः असमर्थ समास कल्पना इति गौरवं भवति।